ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूरव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् ऐदवश्लोकमुषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः మహాత్ములైన మరియు క్షేత్రజ్ఞుని గురించి పలు విధములుగా వివరించారు ఎన్నో వేద మంత్రములలో కూడా ఇది తెలుపబడినది ప్రత్యేకముగా బ్రహ్మసూత్రములలో ఇది సహేతుకముగా మరియు నిశ్చయాత్మకముగా తెలుపబడినది ऋषिभिर्बहुधा गीतं गीतम् ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतं छन्दोभिर्विधैः छन्दोभिर्विधैः पृथक् पृथक् छन्दोभिर्विधैः पृथक् छन्दोभिर्विधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव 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 ब्रह्मसूत्रपदैश्चैव

ऋषिभिर्बहुधा ऋषिभिर्बहुधा गीतं रुशी बहुधा गीतं ऋषिभिर्बहुधा गीतं ऋषिभिर्बहुधा गीतं छन्दोभिर्विधैः छन्दोभिर्विधैः पृथक् पृथक् छन्दोभिर्विधैः पृथक् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव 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 हेतु मद्भिर्विनिश्चितैः हेतु मद्भिर्विनिश्चितैः हेतु मद्भिर्विनिश्चितैः हेतु मद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः हे। मद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैषिभिर्बहुधा गीतं ऋषिभिर्बहुधा गीतम् गीतम। छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः हेतुमद्भिर्विनिश्चितैः मद्भिर्विनिश्चितै हेतु ऋषिभिर्बहुधा गीतम् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् छन्दोभिर्विविधैः पृथक् <laughs> ब्रह्मसूत्रपदैश्चैव <पदाईष्चा> <laughs> ब्रह्मसूत्रपदश्चैव <पदाईष्चा> <laughs> हेतुमद्भिर्विनिश्चितैः हेतुमद्भिर्विनिश्चितैः <laughs> <laughs> ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा हे। गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः मद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैः ब्रह्मसूत्रपदैश्चैव हेतु मद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु ब्रह्मसूत्रपदैश्चैव हेतु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतु ब्रह्मसूत्रपदैश्चैव हेतु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा हे। गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा हे। गीतं छन्दोभिर्विविधैः पृथक् ्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव तु मद्भिर्वि निश्चितैः ऋषिभिर्बहुधा गीतं छन्दो ब्रह्मसूत्र पदैश्चैव निश्चितैः ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः सर्वम् श्रीकृष्णार्पणमस्तु